श्रीमातङ्गीशतनामस्तोत्रम्। श्रीभैरव्युवाच। भगवन् श्रोतुमिच्छामि मातङ्ग्याः शतनामकं यद्गुह्यं सर्वतन्त्रेषु केनापि न प्रकाशितम्। भैरव उवाच। शृणु देवि प्रवक्ष्यामि रहस्यातिरहस्यकं नाख्येयं यत्र कुत्रापि पठनीयं परात्परं। यस्यैकवार पठनात् सर्वे विघ्ना उपद्रवाः नश्यन्ति तत्क्षणात् देवी वह्निनातुलराशिवत्। प्रसन्ना जायते देवी मातङ्गी चास्य पाठतः। सहस्रनाम पठने यत्फलं परिकीर्तितं तत्कोटिगुणितं देवी नामाष्टशतकं शुभम्। अस्य श्रीमातङ्गीशतनामस्तोत्रस्य भगवान् मतङ्ग ऋषिः, अनुष्टुप् छन्दः, मातङ्गी देवता, मातङ्गी प्रीतये, जपे विनियोगः। महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धीरवापी वराङ्गी प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली कराली भगाघोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धखण्डा मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गी क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गी प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च चलत्कुण्डला कामिनी कान्तयुक्ता कपालाचला कालकोद्धारिणी च कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मीः क्षमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा महाशाकयज्ञफलप्राशका च शकह्वा शकह्वा शकाख्या शका च शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा जगन्मातृरूपा जगद्रक्षणा च स्वधावौषडन्ता विलम्बा विलम्बा षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं गोप्यं च सर्वतन्त्रेषु गोपनीयं च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यं च महाभक्त्या पठनीयं सुखोदयं। न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगाये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटकाः सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं। तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च। भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च। धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धीरवापी वराङ्गी। प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली। कराली भगाघोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा। भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा। महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धखण्डा। मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गी। क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी। भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च। धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गी। प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च। चलत्कुण्डला कामिनी कान्तयुक्ता कपालाचला कालकोद्धारिणी च। कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मीः। क्षमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च। शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा। महाशाकयज्ञा फलप्राशका च शकह्वा शकह्वा शकाख्या शका च। शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च। जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा। जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा। जगन्मातृरूपा जगद्रक्षणा च स्वधावौषडन्ता विलम्बा विलम्बा। षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च। महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च। तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा। प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः। सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं। गोप्यं च सर्वतन्त्रेषु गोपनीयं च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यं च महाभक्त्या पठनीयं सुखोदयं। न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगा ये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटकाः सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं। तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च। भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च। धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धीरवापी वराङ्गी। प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली। कराली भगाघोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा। भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा। महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धखण्डा। मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गी। क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी। भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च। धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गी। प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च। चलत्कुण्डला कामिनी कान्तयुक्ता कपालाचला कालकोद्धारिणी च। कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मीः। क्षमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च। शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा। महाशाकयज्ञा फलप्राशका च शकह्वा शकह्वा शकाख्या शका च। शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च। जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा। जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा। जगन्मातृरूपा जगद्रक्षणा च स्वधा वौषडन्ता विलम्बा विलम्बा। षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च। महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च। तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा। प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः। सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं। गोप्यं च सर्वतन्त्रेषु गोपनीयं च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यं च महाभक्त्या पठनीयं सुखोदयं। न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगा ये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटका सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं। तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च। भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च। धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धीरवापी वराङ्गी। प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली। कराली भगाघोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा। भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा। महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धखण्डा। मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गी। क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी। भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च। धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गी। प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च। चलत्कुण्डला कामिनी कान्तयुक्ता कपाला चला कालकोद्धारिणी च। कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मी। क्षमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च। शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा। महाशाकयज्ञा फलप्राशका च शकह्वा शकह्वा शकाख्या शका च। शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च। जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा। जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा। जगन्मातृरूपा जगद्रक्षणा च स्वधा वौषडन्ता विलम्बा विलम्बा। षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च। महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च। तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा। प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः। सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं। गोप्यं च सर्वतन्त्रेषु गोपनीयं च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यं च महाभक्त्या पठनीयं सुखोदयं। न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगाये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटका सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं। तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च। भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च। धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धीरवापी वराङ्गी। प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली। कराली भगाघोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा। भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा। महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धखण्डा। मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गी। क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी। भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च। धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गी। प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च। चलत्कुण्डला कामिनी कान्तयुक्ता कपाला चला कालकोद्धारिणी च। कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मीः। क्षमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च। शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा। महाशाकयज्ञा फलप्राशका च शकह्वा शकह्वा शकाख्या शका च। शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च। जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा। जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा। जगन्मातृरूपा जगद्रक्षणा च स्वधा वौषडन्ता विलम्बा विलम्बा। षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च। महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च। तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा। प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः। सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं। गोप्यं च सर्वतन्त्रेषु गोपनीयं च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यं च महाभक्त्या पठनीयं सुखोदयं। न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगाये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटकाः सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं। तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। महामत्तमातङ्गिनी सिद्धिरूपा। तथा योगिनी भद्रकाली रमा च भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च। धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धीरवापी वराङ्गी प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली कराली भगाघोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा। महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धखण्डा मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गी क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च। धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गी प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च। चलत्कुण्डला कामिनी कान्तयुक्ता कपालाचला कालकोद्धारिणी च। कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मीः। क्षमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च। शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा। महाशाकयज्ञा फलप्राशका च शकह्वा शकह्वा शकाख्या शका च। शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च। जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा जगन्मातृरूपा जगद्रक्षणा च स्वधावौषडन्ता विलम्बा विलम्बा षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च। महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च। तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः। सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं गोप्यं च सर्वतन्त्रेषु गोपनीयं च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यं च महाभक्त्या पठनीयं सुखोदयं न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगाये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटकाः सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च। धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धनेशार्चिता धीरवापी वराङ्गी प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली कराली भगा घोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धखण्डा मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गे क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गी प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च चलत्कुण्डला कामिनी कान्तयुक्ता कपालाचला कालकोद्धारिणी च कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मीः शमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा महाशाकयज्ञा फलप्राशका च शकह्वा शकह्वा शकाख्या शका च शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा जगन्मातृरूपा जगद्रक्षणा च स्वधावौषडन्ता विलम्बा विलम्बा षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं गोप्यञ्च सर्वतन्त्रेषु गोपनीयञ्च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यञ्च महाभक्त्या पठनीयं सुखोदयं न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगाये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटकाः सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं। तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धीरवापी वराङ्गी प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली कराली भगा घोररूपा भगाङ्गी। भगाह्वा भगप्रीतिदा भीमरूपा। भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा। महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धखण्डा। मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गे। क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी। भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च। धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गे। प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च। चलत्कुण्डला कामिनी कान्तयुक्ता कपालाचला कालकोद्धारिणी च। कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मीः। क्षमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च। शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा। महाशाकयज्ञा फलप्राशका च शकह्वा शकह्वा शकाख्या शका च। शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च। जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा। जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा। जगन्मातृरूपा जगद्रक्षणा च स्वधा वौषडन्ता विलम्बा विलम्बा। षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च। महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च। तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा। प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः। सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं। गोप्यं च सर्वतन्त्रेषु गोपनीयं च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यं च महाभक्त्या पठनीयं सुखोदयं। न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगाये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटकाः सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं। तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च। भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च। धनाधीशमाता धनागारदृष्टिर्धनेशार्चिता धीरवापी वराङ्गी। प्रकृष्टप्रभारूपिणी कामरूपा प्रहृष्टा महाकीर्तिदा कर्णनाली। कराली भगाघोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा। भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्द ईहा। महाकारणा कारणा कर्मशीला। कपाली प्रसिद्धा महासिद्धखण्डा मकारप्रिया मानरूपा महेशे महोल्लासिनी लास्यलीलालयाङ्गे क्षमा क्षेमशीला शपाकारिणी च शयप्रीतिदा भूतियुक्ता भवानी भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च धराधीशमाता धरागारदृष्टिर्धरेशार्चिता धीवराधीवराङ्गे प्रकृष्टप्रभारूपिणी प्राणरूपा प्रकृष्टस्वरूपा स्वरूपप्रिया च चलत्कुण्डला कामिनी कान्तयुक्ता कपालाचला कालकोद्धारिणी च कदम्बप्रिया कोटरी कोटदेहा क्रमा कीर्तिदा कर्णरूपा च काक्ष्मीः शमाङ्गी शय प्रेमरूपा शपा च शयाक्षा शयाह्वा शय प्रान्तरा च शवत्कामिनी शारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा महाशाकयज्ञफलप्राशका च शकह्वा शकह्वा शकाख्या शका च शकाक्षान्तरोषा सुरोषा सुरेखा महाशेषयज्ञोपवीतप्रिया च जयन्ती जया जाग्रती योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा जगन्मातृरूपा जगद्रक्षणा च स्वधा वौषडन्ता विलम्बा विलम्बा षडङ्गा महालम्बरूपा सिंहस्ता पदाहारिणी हारिणी हारिणी च महामङ्गला मङ्गलप्रेमकीर्तिर्निशुम्भच्छिदा शुम्भदर्पत्वहा च तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायाद् पायात्। इति ते कथितं देवी नाम्नामष्टोत्तरं शतं गोप्यञ्च सर्वतन्त्रेषु गोपनीयञ्च सर्वदा। एतस्य सतताभ्यासात् साक्षाद्देवो महेश्वरः। त्रिसन्ध्यञ्च महाभक्त्या पठनीयं सुखोदयं न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात्। स्वकृतं यत्तदेवाप्तं तस्मादावर्तये सदा। सदैव सन्निधौ तस्य देवी वसति सादरम्। अयोगाये तवैवाग्रे सुयोगाश्च भवन्ति वै। त एव मित्रभूताश्च भवन्ति तत्प्रसादतः। विषाणिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान्। लोता विस्फोटकाः सर्वे शमं यान्ति च तत्क्षणात्। जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः। अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात्। यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं। तत्सर्वं लभते मर्त्यो महामाया प्रसादतः। श्रीरुद्रयामले मातङ्गी शतनाम स्तोत्रं श्रीमातङ्गी देव्यार्पणमस्तु। ॐ श्रीमातङ्गिन्यै नमः।